नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां हार्दं स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। गतदिने सम्पूर्णभारते गीताजयन्ती महता उल्लासेन आयोजिता। स्थाने स्थाने सामूहिकाः गीतापाठाः विशिष्टव्याख्यानानि च आयोजितानि। अमेरिकादेशस्य नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड् ट्रम्पः रिपब्लिकन् पक्षस्य कार्यकर्ता हरमीत ढिल्लो इत्यस्यै नागरिकाधिकारस्य सहायकमहान्यायिकरूपेण नियुक्तवान्। ट्रम्पमहोदयेन उक्तं यत् हरमीत न्यायविभागे स्वस्य नूतनभूमिकायाम् अमेरिकादेशस्य संवैधानिकाधिकारस्य रक्षिका भविष्यति। भारतीयरिजर्ववित्तकोषस्य 26तमः गवर्नरः सञ्जय मल्होत्रा कार्यभारं स्वीकृतवान्। पदं स्वीकृत्य सः अवदत् यत् RBI जनहितं मनसि कृत्वा स्वनिर्णयान् गृह्णीयात्। एतदतिरिक्तं नीतौ स्थिरताम् आनेतुं केन्द्रं भविष्यति। भारतीयप्रौद्योगिकीसंस्थाने IIT जम्मू इत्यत्र स्मार्ट् इण्डिया हैकथॉन 24+2000 इत्यस्य शुभारम्भः भारतस्य नवीनतायां प्रौद्योगिक्याः उत्कृष्टतायाः च प्रति इदं महत्त्वपूर्णं सोपानं वर्तते। हिमाचलप्रदेश सर्वकारस्य वर्षद्वयस्य पूर्णतावसरे भव्यः समारोहः। सर्वकारेण 6 नूतना योजनाः समारब्धाः। प्राकृतिककृषिं वर्धयितुं मुख्यमन्त्रिणा सुखविन्दर सिंह सुक्खुना बलं दत्तम्। हिमाचलप्रदेशस्य मण्डीमण्डलस्य नेरचौकस्य श्रीलालबहादुरशास्त्री चिकित्सालयस्य समीपस्थे क्षेत्रे चाकदागोहर ग्रामस्य भोजनापणे अग्निप्रकोपे अनिलकोशस्य आकस्मिकस्रावस्य कारणेन 7 जनाः अत्यन्तरूपेण दग्धाः। फीफा फुट्बाल् महिला विश्वकप् 27-2000 क्रीडायाः आयोजनं ब्राज़ीलदेशे भविष्यति इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं imsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।